जय श्री कृष्ण। ओम। मनु भैया। हो, म्हणा ना। जी जी, बोलिए। ओम विष्णु विष्णुर्वषट्कारो भूतभव्य भवत्प्रभुः भूतकृत् भूतभृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्यय पुरुष साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदान्नेता प्रधान पुरुषेश्वरः नारसिंह वपुः श्रीमान् केशव पुरुषोत्तमः सर्वशर्व शिवस्थाणुर्भूतादिर्निधिरव्ययः संभवो भावो न भर्ता प्रभव प्रभुरीश्वरः स्वयंभू शंभुरादित्य पुष्कराक्षो महास्वनः अनादिनिधनो धाता विधाता धातुरुत्तमः अप्रमेयो ऋषिकेश पद्मनाभो अमरप्रभुः विश्वकर्मा मनस्त्वष्टा स्थविष्ठस्थविरो ध्रुवः अग्राय शाश्वतकृष्णो लोहिताक्ष प्रतर्दनः प्रभुतस्त्रिकुब्धाम पवित्रं मंगलं परम् ईशान प्राणद प्राणो ज्येष्ठ श्रेष्ठ प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमक्रमः अनुत्तमो दुरादर्श कृतज्ञ कृतिरात्मवान् सुरेश शरणं शर्म विश्वरेता प्रजाभवः अहः संवत्सरो व्याल प्रत्यय सर्वदर्शनः अज सर्वेश्वर सिद्धि सिद्धि सर्वाधिरच्युत वृषाक पिरमेयात्मा सर्वयोग विनिसृतः वसुर्वसुमना सत्य समात्मा समितः समः अमोघ पुंडरीकाक्ष वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा बभ्रुर्विश्वयोनि शुचिश्रवः अमृत शाश्वतस्थानुर्वरारोहो महातपः सर्वगः सर्वविद्भानुर्विश्वक्षेणो जनार्दनः वेदो वेदविदव्यङ्गो वेदाङ्गो वेदवित्कविः लोकाध्यक्ष सुराध्यक्षो धर्माध्यक्ष कृताकृतः चतुरात्मा चतुर्युगश्चतुर्दंष्ट चतुर्भुजः भ्राजिष्णुर्भोजनं भोक्ता सहिष्णु जगदादिजः अनघो विजयो जेता विश्वयोनि पुनर्वसुः उपेन्द्रो वामनः प्रांशुर्मोघ शुचिर्जितः अतीन्द्र संग्रह सर्गो धृतात्मा नियमो यमः वैद्यो वैद्य सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्देश्य वपु श्रीमान् अमेयात्मा महादिदृक् महेश्वासो महिर्भर्ता श्रीनिवास सतांगतिः अनिरुद्ध सुरानंदो गोविंदो गोविदांपतिः मरीचिर्दमनो हंस सुपर्णो भुजगोत्तमः हिरण्यनाभ सुतपा पद्मनाभ प्रजापतिः अमृत्यु सर्वदृक्सिंह संधाता संधिमा स्थिरः अजो दुर्मर्शन शास्ता विश्रुतात्मा सुरारिः गुरुर्गुरुतमो धाम सत्य सत्य पराक्रमः निमिषो निमिषस्त्रग्वी वाचस्पतिरुदारदिः अग्रणीर्ग्रामणि श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्ष सहस्रपात् आवर्तनो निवृत्तात्मा संवृतः संप्रमर्दनः अहः संवर्तको वह्निरनिलो धरणीधरः सुप्रसाद प्रसन्नात्मा विश्वदृक् विष्णुभुक् विभुः सत्कर्ता सत्कृतः साधुर्जह्नुर्नारायणो नरः असंख्येयो प्रमेयात्मा विशिष्ट सृष्टकुच्छुचिः सिद्धार्थ सिद्ध संकल्प सिद्धिद सिद्धिसाधनः वृषाहि वृषभो विष्णु वृषप्रभा वृषोदरः वर्धनो वर्धमानश्च विविक्त श्रुतिसागरः सुभुजो दुर्धरो वाग्मी महेंद्रो वसुदो वसुः नैकरूपो बृहद्रूप शिपिविष्ट प्रकाशनः ओजस्तेजो द्युतिधर प्रकाशात्मा प्रतापनः रुद्धस्पष्टाक्षरो मंत्रश्चंद्रासुर भास्कर द्युतिः अमृता शुद्भवो भानु शशबिन्दु सुरेश्वरः औषध जगत सेतु सत्यधर्म पराक्रमः भूतभव्य भवन्नाथ पवनः पावनो नलः कामः कामकृत् कान्त काम कामप्रद प्रभुः युगादिकृत युगावर्तो नैकमायो महाशनः अदृश्यो व्यक्तरूपश्च सहस्रजित् अनन्तजित् इष्टो विशिष्ट शिष्टेष्ट शिखण्डी नहुषो वृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अच्युतः प्रथितः प्राण प्राणदो वासवानुजः अपानिद्रधिष्ठानम् अप्रमत्त प्रतिष्ठितः स्कंद स्कंदधरो धूर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानुरादिदेव पुरंदरः अशोकस्तारणस्तारः शूरशौर्यनेश्वरः अनुकूल शतावर्त पद्मी पद्मनिभेक्षणः पद्मनाभो रविन्दाक्ष पद्मगर्भ शरीरभृत् महर्दि रुद्रो वृद्धात्मा महाष्टो गरुडध्वजः अतुल शर्वो भीम समयज्ञो हविर्हरिः सर्वलक्षण लक्षण्यो लक्ष्मीवान् समितिञ्जयः विक्षरो रोहितो मार्गो हेतुर्धामोदरसहः महीधरो महाभागो वेगवान् मिताशनः उद्भव शोभनो देव श्रीगर्भ परमेश्वरः। करणं कारणं कर्ता विकर्ता गहनो गुहः व्यवसायो व्यवस्थान संस्थान स्थानदो ध्रुवः परधिर परम स्पष्ट तुष्ट पुष्ट सुभेक्षणः रामो विरामो विर्जो मार्गो नेयो नयो नयः वीर शक्तिमतां श्रेष्ठो धर्मो धर्म विदुत्तमः वैकुंठः पुरुष प्राण प्राणद प्रणव पृथुः हिरण्यगर्भ शत्रुघ्नो व्याप्तो वायुर्धोक्षजः ऋतुसुदर्शन काल परमेष्टि परिग्रहः उग्र संवत्सरो दक्ष विश्रामो विश्वदक्षिणः विस्तारस्थावरस्थानुप्रमाणं बीजमव्ययम् अर्थोऽनर्थो महाकोशो महाभोगो महाधनः अनिर्विनन सविष्टोभूर्धर्मयूपो महामकः नक्षत्रनेमिर्नक्षत्री समक्षाम सनिहनः यज्ञेज्यो महेजश्च क्रतुः सत्रं सतां गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमं सुव्रतः सुमुखः सूक्ष्म सुघोष सुपद सुहृत् मनोहरो जितक्रोधो वीरबाहुर्विदारणः स्वपनः स्ववशो व्यापी नैकात्मा नैककर्मकृत् वत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वरः धर्मकुप् धर्मकुत् धर्मी सदसत्शरमक्षरम् अविज्ञाता सहस्रांशुर्विधाता कृतलक्षणः गभस्तनेमि सत्वस्त सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवहृद्गुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः शरीरभृत् शरीरभृत् शरीरभूत भृद्भोक्ता कपीन्द्रो भूरिदक्षिणः सोमप मृतप सोम कुरुजित् पुरुषोत्तमः विनयो जते विनयो जय सत्यसंधो दाशार्हर सात्वतां पतिः जीवो विनयिता साक्षी मुकुन्दो विक्रमः अम्भो निधिरनन्तात्मा महोदति शयोन्तकः अजो महारः स्वभाव्यो जितामित्र प्रमोदनः आनन्दो नन्दनो नन्द सत्यधर्म त्रिविक्रमः महर्षि कपिलाचार्य कृतज्ञो मेदिनीपतिः त्रिपदस्त्रिदशाध्यक्षो महाशृङ्ग कृतान्तकृत् महावराहो गोविन्द सुषेण कनकाङ्गदिः गुह्यो ववीरो गहनो गुप्तश्चक्र गदाधरः वेदा स्वाङ्गोजित कृष्णो दृढसङ्कर्षणोचितः वरुणो वारुणो वृक्ष पुष्कराक्षो महामनः भगवान् भगहानन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्य सह विष्णुर्गतिसत्तमः सुधन्वा खण्डपरशु दारुणो द्रविणप्रदः दिविस्पृक् सर्वदृक् व्यासो वाचस्पतिरयो निजः त्रिसामा सामगस्साम निर्वाणं भेषजं भिषक् संन्यासकृशमशान्तो निष्ठा शान्तिपरायणम् शुभांग शान्तिद्रस्रष्टा कुमुदः कुवलेशयः गोहितो गोपतिर्गोप्ता वृषभाक्ष वृषप्रियः अनिवर्ती निवृत्तात्मा संक्षिप्ता सीमकृच्छिवः श्रीवत्सा श्रीनिवास श्रीपति श्रीमतांवरः श्रीधर श्रीश श्रीनिवास श्रीनिधि श्रीविभावनः श्रीधर श्रीकर श्रेय श्रीमान लोकत्रयाश्रयः स्वक्ष स्वंग शतानंदो नंदिर्ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सत्कीर्तिर्छिन्न संशयः उदीर्ण सर्वतश्चक्षुष अनिश शाश्वत स्थिरः भूषयो भूषणो भूतिर्विशोक शोकनाशनः अर्चिस्मा नर्चितः कुंभो विशुदात्मा विशोधनः अनुरुद्धो प्रतिरथः प्रद्युम्नो मितविक्रमः कालनेमि निहावीर शौर्य शूरजनेश्वरः त्रिलोकात्मा त्रिलोकेश केशव केशिहा हरिः कामदेव कामपाल कामिकान्तकृतागमः अनिर्देश्य वपुर्विष्णुर्वीरोऽनन्तो धनञ्जयः ब्रह्मण्यो ब्रह्मकृत् ब्रह्म ब्रह्म विवर्धनः ब्रह्मविद् ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाक्रमो महाकर्मा महातेजा महोरगः महाकर्तुर्महायज्वा महायज्ञो महाहविः स्तव्यस्तव प्रियस्तोत्रं स्तुतिस्तोतारणप्रियः पूर्णः पूरयिता पुण्य पुण्यकीर्तिरनामयः मनोजवस्तीर्थकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुमनाहविः सद्गति सत्कृति सत्ता सद्भूति सत्परायणः सूरसेनो यदुश्रेष्ठ सन्निवास सुयामुनः भूतावासो वासुदेव सर्वासु निलयो नलः दर्पः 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 दर्पदो दृप्तो दुर्धरो छापराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्त शतमूर्ति शताननः एको नैकः सः यत्तत्पदमनुत्तमम् लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्गश्चन्दनागदिः वीरः विषमशून्य धृताशिरश्चलश्चलः अमानी मानदो मान्यो लोकस्वामी त्रिलोकदृक् सुमेधा मेधजो धन्य सत्यमेधा धराधरः तेजो वृषो द्युतिधरः सर्वशस्त्रभृतां प्रग्रहो निग्रहो वग्रो नैकशृङ्गो गदाग्रजः चतुर्मूर्ति चतुर्बाहु चतुर्व्यूह चतुर्गतिः। चतुरात्मा चतुर्भाव चतुर्वेद विदेकपात् समावर्तो निवृत्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिः शुभांगो लोकसारंग सुतन्तुस्तन्तुवर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भव सुन्दर सुन्दो रत्ननाभ सुलोचनः अर्को वाजसन शृंगी जयंत सर्वविजयी सुवर्णबिंदु रक्षोभ्य सर्ववागीश्वरेश्वरः महारुदो महागर्तो महाभूतो महानिधिः कुमुदः कुन्दरः कुन्द पर्जन्य पावनो नीलः अमृतांशो मृतोऽपु सर्वज्ञ सर्वतोमुखः सुलभ सुरत सुम सुलभ सुरत सिद्ध शत्रुजी शत्रुतापनः नेग्रो दोदुम्भ्रो स्वस्तश्चानुरान्ध्र निषूदनः सहस्राक्षी सप्तजिह्वा सप्तेधा सप्तवाहनः अनघोर अमूर्तिरनघो भयकृत् भयनाशनः अनुबृहत्कृशस्थूलो गुणभृन्निर्गुणो महान् अधृत स्वधृत स्वास्य प्राग्वंशो वंशवर्धनः भारभृत् कथितो योगी योगीश सर्वकामदः आश्रम श्रमण साम सुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दमयिता दमः अपराजितः सर्वसहो नियन्ता नियमो यमः सत्त्ववान् सात्विक सत्य सत्यधर्म परायणः अभिप्राय प्रियार्होर्ह प्रियपुत्प्रीतिवर्धनः विहायस गतिर्ज्योतिर्सुरुचिर्हुतभुग्विभुः रवि विरोचन सूर्य सविता रविलोचनः अनन्तो हुतभुग्भोक्ता सुखदो नैपजो व्रजः अनिर्विण्ण सदामर्षि लोकाधिष्ठानमद्भुतः सना सनातनतम कपिर कपिरप्ययः स्वस्तिद स्वस्तिकृ स्वस्तिभुक् स्वस्तिद स्वस्तिकृ स्वस्ति स्वस्तिभुक् स्वस्ति दक्षिणः अरौद्र कुंडली चक्री विक्रमीर्जित शासनः शब्दातिग शब्दसः शिशिर शर्वरीकरः अक्रूर पेशलो दक्षो दक्षिण शमिनावरः विद्वत्तमो वीतभय पुण्यश्रवण कीर्तनः उत्तारणो दुष्पतिः पुण्य दुःस्वप्ननाशनः वीरः रक्षणः सन्तो जीवनः पर्यवस्थितः अनन्तरूपो अनन्तश्री जितमनिर्भयापहः चतुरस्रो गभीरात्मा विदिशो व्यादिशो दिशः अनादि गुरुः लक्ष्मी सुवीरो रुचिराङ्गदः जननो जन जन्मादिर्भीमो भीम पराक्रमः आधार निलयो धाता पुष्पः स प्रजागरः दुर्लभ सत्पताचारः प्राणद प्रणवपनः प्रमाणं प्राणनिलय प्राणभृत् प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्म मृत्यु जरातिगः भूर्भुवः स्वस्तरस्तारो सविता प्रपितामहः यज्ञो यज्ञो यज्ञपतिर्यज्वा यज्ञांगो यज्ञवाहनः यज्ञकृत् यज्ञकृत् यज्ञ यज्ञभुक् यज्ञसाधनः यज्ञातकृत् यज्ञगुहे अन्नमन्नाद एव च आत्मयोनि स्वयं जातो वैखानः सामगायनः देवकी नन्दनस्रष्टा क्षितिशः पापनाशनः शङ्खभृन्नन्दकी चक्री शारङ्घन्वा गदाधरः रथाङ्गपाणि रक्षोभ्यः सर्वप्रहरणायुधः शङ्खभृन्नन्दकी चक्री शारङ्घन्वा गदाधरः रथाङ्गपाणि रक्षोभ्यः सर्वप्रहरणायुधः सर्वप्रहरणायुध ओम नम इति।